ते प्रज्ञापारमिताय। आर्यावलोकितेश्वरो बोधिसत्त्वो गम्भीरां प्रज्ञापारमिताकर्यं चारमनो व्यावलोकति स्मृतिम् आलम्ब्य। न रूपं शून्यता शून्यतैव रूपं, रूपं न पृथक् शून्यता शून्यतया न पृथग् रूपं। यरूपं स शून्यता या शून्यता तद् रूपम्। एवमेव वेदना संज्ञा संस्कार विज्ञानानि। शारिपुत्र, रूपं न पृथक् शून्यता, न ज्ञानं न प्राप्तिः न भावो न भावः। तस्मात् शारिपुत्र, प्राप्तित्वात् बोधिसत्त्वस्य प्रज्ञापारमितामाश्रित्य विहरति। चित्तम् अविक्षिप्तं क्लेशविप्रमोक्षः तस्य परमं निर्वाणं त्रयकालबुद्धा प्रज्ञापारमितामाश्रित्य अनुत्तरां सम्यक् सम्बोधिम् अभिसम्बुद्धा।